ॐ डिं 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 कत डिम्ब डिम्ब नभुरूपाणौ सदा यस्य वे पुं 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 कत सर्पजालहृदयं घं घं च घण्टारवं बं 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 कत बम्ब बम्ब वहनं कारुण्यपुण्यात्परं भं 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 कत भम्ब भम्ब नयनं ध्यायत् शिवं शङ्करं यावत् तोये धरा धरा धर धरा धारा धरा भूधरा यावत् चारु सुचारु चारु चमरं चामीकरं चामरं यावत् रावण राम राम रमणं रामायणे श्रूयतां तावत् भोग भोगमतुलं योग्यायते नित्यशः यस्याग्रे द्राट द्राट द्रुतुडुममलं टं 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 तैलं तैलं तु तैलं कुकुकुकुकुखं खं खकं खं खकं खं डं सं डुडं सं डुहि डुहि चकितं भूपकं भूयनालं ध्यायस्ते विप्रगाः सवसति सबलः पातु वः चन्द्रचूडः गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं खड्गं च सितं सितश्च वृषभः कर्णे सिते कुण्डले गङ्गाफने सितः जटपशुपते सनन्द्रः शीतमूर्धनि सोऽयः सर्वसितो ददातु विभवं पापक्षयं सर्वदा सोऽयं सर्वसितो ददातु विभवं पापक्षयं सर्वदा।